नरो जगच्चित्रिकमन्त्रे रामनामाभिरक्षितम् यागण्डे वारये तस्याकरस्ता सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां मां सर्वप्रभो तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलो फलं कलाक्षौ चिरकृष्णादीनां वरो फलमूलासिनौ रासौ तापसौ ब्रह्मचार्यौ पुत्रो दशरथस्यैतौ भ्रातरौ रक्षतां सन्नद्धा कवची खड्गी चापबाण गरो युवा गच्छन् मनो रथान्नश्च रामा पातु शरत्मणः रामो दासरथी सूरो लक्ष्मणानुचरो वरी काकुत्स्थापुना कौशल्येयो रघुत्तमा वेदान्तवेद्यो यज्ञेशा पुराणगुरुः